अथ कपिलदर्शनं चत्वारिंशः सर्गः। देवतानां वचः श्रुत्वा भगवान् वै पितामहः प्रत्युवाचासु सन्त्रस्तान् कृतान्ताबलमोहितान्। यस्येयं वसुधा कृत्स्ना वासुदेवस्य धीमतः महिषी माधवस्येषा स एष भगवान् प्रभुः। कापिलं रूपमास्थाय धारयित्यनिशं धरम् तस्या कोपाग्निना दग्धा भविष्यन्ति नृपात्मजाः। पृथिव्याश्चापि निर्भेदो धृष्ट एव सनातनः। सगरस्य च पुत्राणां विनाशो दीर्घजीविनां पितामहवचः श्रुत्वा त्रयस्त्रिंशदिरिन्दमा देवाः परमसंहृष्टाः पुनर्जग्मुर्यथागतं। सगरस्य च पुत्राणां प्रादुरासीन्महात्मनां पृथिव्यां भिद्यमानायां निर्घाता मुनिः स्वनः। ततो भित्वा महीं सर्वे कृत्वा चापि प्रदक्षिणं सहिता सागराः सर्वे पितरं वाक्यमब्रुवन्। परिक्रान्ता मही सर्वा सत्त्वावन्तश्च सूदिताः देवदानवरक्षांसि पिशाचोरगपन्नगाः। न चापश्यामहेश्वं त्वम् अश्वहर्तारमेव च किं करिष्याम भद्रन्ते बुद्धिरत्रा विचार्यतां। तेषां तद्वचनं श्रुत्वा पुत्राणां राजसत्तमः समन्योरब्रवीद्वाक्यं सगरो रघुनन्दन भूयः कथनसंभद्रं वो निर्भिद्या वसुधातलम्। अश्वहर्तारमासाद्या कृतार्थश्च निवर्तत पितुर्वचनमासाद्या सगरस्य महात्मनः षष्टिः पुत्रसहस्राणि रसातलमभिद्रवन् खन्यमाने। ततस्तस्मिन् ददृशुः पर्वतोपमं दिशा गजं विरूपाक्षं धारयन्तं महीतलं। सपर्वतावनां कृत्स्नां पृथिवीं रघुनन्दन शिरसा धारयामासा विरूपाक्षो महागजः। यदा पर्वणिकाकुत्स्था विश्रमार्थं महागजः खेदाच्छालयते शीर्षं भूमिकम्पस्तदा भवेत्। तं ते प्रदक्षिणं कृत्वा दिशापालं महागजं मानयन्तो हि ते रामा जग्मुर्भित्वा रसातलं। ततः पूर्वां दिशं भित्त्वा दक्षिणां बिभिदुः पुनः। दक्षिणस्यामपि दिशा ददृशुस्ते महागजं महापद्मं महात्मानं सुमहत्पर्वतोपमं शिरसा धारयन्तं गां विस्मयं जग्मुरुत्तमं। ततः प्रदक्षिणं कृत्वा सगरस्य महात्मनः षष्टिः पुत्रसहस्राणि पश्चिमां बिभिदुर्दिशं पश्चिमायामपि दिशा महान्तामवलोपमं। दिशा गजं सौमनसं ददृशुस्ते महाबलाः तं ते प्रदक्षिणं कृत्वा पृष्ट्वा चापि निरामयं खनन्तः समुपक्रान्ता दिशं हैमवतीं। ततः उत्तरस्यां रघुश्रेष्ठा ददृशुर्महीपाण्डरं भद्रं भद्रेण वपुषा धारयन्तं महीमिमां। समालभ्या ततः सर्वे कृत्वा चैनं प्रदक्षिणं षष्टिः पुत्रसहस्राणि बिभिर्दुर्वसुधातलम्। ततः प्रागुत्तरां गत्वा सागराः प्रथियेतां दिशं रोषादभ्याखनन् सर्वे पृथिवीं सगरात्मजाः। ते तु सर्वे महात्मानो भीमवेगा महाबलाः ददृशुः कपिलं तत्र वासुदेवं सनातनं हयं चातस्य देवस्याचरन्तामविधूरतः। प्रहर्षमतुलं प्राप्ताः सर्वे ते रघुनन्दन ते तं हयहरं ज्ञात्वा क्रोधपर्याकुलेक्षणाः खनित्रलाङ्गलधरा नानावृक्षशिलाधराः अभ्यधावन्त संक्रुद्धास्तिष्ठेति चाब्रुवन् अस्माकं त्वं हि तुरगं यज्ञियं हृतवानसि दुर्मेधस्त्वं हि सम्प्राप्तान् विद्धि नः सगरात्मजान्। श्रुत्वा तु वचनं तेषां कपिलो रघुनन्दन रोषेणा महताविष्टो हुङ्कारामकरोत्तदा। ततस्तेन प्रमेयेण कपिलेन महात्मना भस्मराशीकृताः सर्वे काकुत्स्थाः सगरात्मजाः। ॐ तत्सत्। इति श्रीमद्वाल्मीकये
श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे कपिलदर्शनं नाम 40 सर्गः। अथ 41 सर्गः। सगरयज्ञसमाप्ति। पुत्रांश्चिरगतान् ज्ञात्वा सगरो रघुनन्दन नप्तारामब्रवीद् राजा दीप्यमानं स्वतेजसा शूरश्चाकृतविद्यश्च पूर्वैस्तुल्योऽसि तेजसा पितॄणां गतिमन्विच्छायेन चाश्वोपवाहितः अन्तर्भौमानि सत्त्वानि वीर्यवन्ति महान्ति च तेषां त्वं प्रतिघातार्थं सासिं गृह्णीष्वकार्मकम् अभिवाद्याभिवाद्यं स्वं हत्वा विघ्नकरानपि सिद्धार्थः सन्निवर्तस्व मम यज्ञस्य पारगः एवमुक्तोऽंशुमानान् सम्यक् सगरेण महात्मना धनुरादाय खड्गञ्च जगामा लघुविक्रमः सखान्तं पितृभिर्मार्गम् अन्तर्भौमं महात्मभिः प्रापाद्यत नरश्रेष्ठास्तेन राज्ञाभिचोदितः देवदानवरक्षोभिः पिशाचपतगोरगैः पूज्यमानं महातेजा दिशा गजमपश्यत सतं प्रदक्षिणं कृत्वा पृष्ट्वा चैव निरामयं पितॄन् स परिपप्रच्छा वाजीहर्तारमेव च दिशा गजस्तु तच्छ्रुत्वा प्रत्याहंशो वचः आसमञ्जाकृतार्थस्त्वं सहाश्वाप् शीघ्रमेष्यसि तस्य तद्वचनं श्रुत्वा सर्वानेवादिशा गजान् यथाक्रमं यथा न्यायं प्रष्टुं समुपचक्रमे तैश्च सर्वे दिशापालैः वाक्यज्ञैवाक्यकोविदैः पूजितः सह यच्चैवाङ्गन् पूजितः सह शैवाङ्गास्तासीद्याभिचोदितः तेषां तद्वचनं श्रुत्वा जगामा लघुविक्रमः भस्मराशीकृता यत्र पितरस्तस्य सागराः स दुःखावशमापन्ना स्वसमञ्जसुतस्तदा चुक्रोशा परमार्थस्थो वधा तेषां सुदुःखितः यज्ञियं चाहयं तत्र चरन्तामविदूरतः ददर्शा पुरुषव्याघ्रो दुःखशोकसमन्वितः स तेषां राजपुत्राणां कर्तुकामो जलक्रियां सलिलार्थी महातेजा न चाप्यश्च जलाशयं विसार्या विनिपुणां दृष्टिं ततो पश्यत् खदाधिपम् पितॄणां मातुलं रामा सुपर्णामनिलोपमं स चैनामब्रवीद्वाक्यं वैनतेयो महाबलः मा शुचः पुरुषव्याघ्रावधोऽयं लोकसम्मतः कपिलेन प्रमेयेण दग्धा हि मे महाबलाः सलिलं नार्हसि प्राज्ञा दातुमेषां हि लौकिकं गङ्गा हिमवतो ज्येष्ठा दुहितः पुरुषशभ तस्यां कुरु महाबाहो पितॄणां तु जलक्रियाम्। तत्स इति श्रीमद् रामायणे वाल्मीकये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे सगरयज्ञसमाप्तिः नाम 41 सर्गः। 42 सर्गः। भगीरथवरप्रदानम्। कालधर्मं गते रामा सगरे प्रकृतिजनाः राजानां रोचयामासुं रंशुमन्तं सुधार्मिकं स राजा सुमहासेनादंशुमान् रघुनन्दन तस्य पुत्रो महानासीत् दिलीपा इति विश्रुतः तस्मिन् राज्यं समावेश्य दिलीपे रघुनन्दन हिमवज्जिकरे पुण्ये तपस्तेपे सुदारुणं 32 सहस्राणि वर्षाणि सुमहायशाः तपोवनं गतो राजा स्वर्गं लेभे महायशाः दिलीपस्तु महातेजाः श्रुत्वा पैतामहं वधं दुःखोपाहतया बुद्ध्या निश्चयं नाध्यगच्छत कथं गङ्गावतरणं कथं तेषां जलक्रिया तारयेयं कथं चैतानिति चिन्तापरोऽभवत् तस्य चिन्तयतो नित्यं धर्मेण विदितात्मनः पुत्रो भगीरथो नामा जज्ञे परमधार्मिकः दिलीपस्तु महातेजा यज्ञैर्बहुभिरष्टवान्
त्रिंशद्वर्षसहस्राणि राजा राज्यमकारयत् अगत्वा निश्चयं राजा तेषामुद्धरणं प्रति व्याधिना नरशार्दूलाकालधर्ममुपेयिवान् इन्द्रलोकं गतो राजा स्वार्जितेनैव कर्मणा राज्ये भगीरथं पुत्रामभीषिच्य नरर्षभं भगीरथस्तु राजर्षिर्धार्मिको रघुनन्दन अनपत्यो महातेजाः प्रजाकामः स चाप्रजाः मन्त्रीष्वाधाय तद्राज्यं गङ्गावतरणे रतः स तपो दीर्घमातिष्ठद्गोकर्णे रघुनन्दन ऊर्ध्वबाहुः पञ्चतपामासाहारो जितेन्द्रियः तस्या वर्षसहस्राणि घोरे तपसि तिष्ठतः अतीतानि महाबाहो तस्य राज्ञो महात्मनः सुप्रीतो भगवान् ब्रह्मा प्रजानां पतिरीश्वरः ततः सुरगणैः सार्धम् उपागम्य पितामहः भगीरथं महात्मानं तप्यमानामथाब्रवीत् भगीरथ महाभागा प्रीतस्तेऽहं जनेश्वर तपसा चासु तप्तेन वरं वरय सुव्रत तमुवाच महातेजाः सर्वलोकपितामहं भगीरथो महाभागः कृताञ्जलिरुपस्थितः यदि मे भगवान् प्रीतो यद्यस्ति तपसः फलं सगरस्यात्मजाः सर्वे मत्तः सलिलमाप्नुयुः गङ्गाया सलिलक्लिन्ने भस्मन्येषां महात्मनां स्वर्गं गच्छेयुरत्यन्तां सर्वे मे प्रपितामहाः देयतां सन्ततिर्देवानावसीदेत् कुलं जनः इक्ष्वाकूणां कुले देवा एष मेस्तु वरः परः उक्ता वाक्यं तु राजानं सर्वलोकपितामहः प्रत्युवाचा शुभां वाणीं मधुरां मधुराक्षरां मनोरथो महानेशा भगीरथमहारथ एवं भवतु भद्रन्ते इक्ष्वाकुकुलवर्धनः इयं हैमवती गङ्गा ज्येष्ठा हिमवतः सुता तां वै धारयितुं शक्तो हरस्तत्र नियुज्यतां गङ्गायाः पतनं राजन् पृथिवीं न सहिष्यते तां वै धारयितुं वीरा नान्यं पश्यामि शूलिनः तमेवामुक्त्वा राजानं गङ्गां चाभाष्य लोककृत् जगामात्रिदवं देवः सह सर्वैर्मरुद्गणैः ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहिकायां बालकाण्डे भगीरथवरप्रदानं नाम द्विचत्वारिंशः सर्गः तत्सत्।